धाराय वृषा अपवस्व देवयोः अव्यो वारे स्वस्मयोः अभित्यं मध्यं मदमिन्द्रविन्द्र इतिक्षर अभिवादिनो अर्वातः अभित्यं भोर्यं मदं सुवानो अर्षपवित्र अभिवाजमुदश्रवाः अनुद्रप्सा स इन्दव आपो न प्रवता आसरन् पुनाना इन्द्रमाशत यमत्यामिव वाजिनं मृजन्ति योषानोदश वने क्रीडन्तमत्याविं तङ्गोभिर्वृषाणं रसम्मदायते सुतम्भराय संसृज देवो देवाय धारयेन्द्राय पवते सुतः पयो यदस्य पीपयाते आत्मा यज्ञस्य रम्या आशश्वानः पावते सुतः रत्नन्निपातिकाव्यम् एवापो नानयुर्मदम् अधिष्ठवीतये गुहाचिद्ददिशे गिराः।